नमस्ते रुद्रमन्यवभूतोदरिषभे नमः नमस्ते अस्तुधन्वने बाहुभ्यामुतते नमः यातइषु शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातमतजानो रुद्रमृडया याते रुद्रशिवा तनूरघोरापातकाशी त्वयानस्तनुवाशं तमया गिरिशन्ताभिजागशीः यामिषिं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अध्यवोषदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये चेमागं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशा हेडईमहे सर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि स दृष्ट्वा मृडयाकिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोरार्त्नयोर्ज्याम् याश्च देहस्त इषवः पराता भगवो वप अवदत्यधनुस्त्वं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन्तनः कपर्दिनो विशल्यो बाणवागम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदत्समयक्ष्मया परिभुजा अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मिन् निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिव श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्चे घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवेताय सत्त्वनां पतये नमः नमः सहमानायुनि व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेर परिचरायारण्यानां पतये नमो नमः सृकाविघागुंसद्भ्यो मुष्णदां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्यः पतये नमो नम उष्णेषिणे गिरिचराय कुरुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नम आत्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो आयश्चभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः
धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्ष रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इचकृभ्यो वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च गिरा नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ध्याय च वस्वन्याय च नमः श्रोतस्याय च द्वीप्याय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरधाय च नमः शूराय च अवभिन्दते च नमो भर्मिणे च वरूधिने नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च